अथ सप्तदशोऽध्यायः। श्रीशुक उवाच इत्युक्ता सादिति राजन् स्वभर्त्रा कश्यपेन वै अन्वतिष्ठद्व्रतमिदं द्वादशाहमतन्द्रिता चिन्तयन्त्येकया बुद्ध्या महापुरुषमीश्वरं प्रगृह्येन्द्रियदुष्टाश्वान् मनसा बुद्धिसारथिः मनश्चैकाग्रया बुद्ध्या भगवत्यखिलात्मनि वासुदेवे समाधाय चचारः पयोव्रतं तस्याः प्रादुर्भूत्तात भगवानादिपूरुषः पीतवासाश्चतुर्बाहुः शङ्खचक्रगदाधरः तं नेत्रगोचरं वीक्ष्य सहसोत्थाय सादरं ननाम भुवि कायेन दण्डवत्प्रीतिविह्वला सोत्थाय बद्धाञ्जलिरीडितुं स्थिता नोत्सेह आनन्दजलाकुलेक्षणा बभूव तूष्णीं पुलकाकुलाकृतिस्तद्दर्शनात्युत्सवगात्रवेपथुः प्रीत्या शनैर्गद्गदया गिरा हरिं तुष्टावसा देव्यदितिः कुरुद्वः उद्वीक्षति सा पिबतीव चक्षुषा रमापतिं यज्ञपतिं जगत्पतिम् अदितिरुवाच यज्ञेश यज्ञपुरुषाच्युततीर्थपादतीर्थश्रवः श्रवणमङ्गलनामधेय आपन्नलोकवृजिनोपशमोदयाद्य शम्नः क्रुधीश भगवन्नसि दीननाथः विश्वाय विश्वभवनस्थितिसंयमाय स्वैरं गृहीतपुरुषक्तिगुणाय भूम्ने स्वस्थाय शश्वदुपबृंहितपूर्णबोध व्यापादितात्मतमसे हरये नमस्ते आयुः परं वपुरभीष्टमतुल्यलक्ष्मीर्द्यो भूरसाः सकलयोगगुणास्त्रिवर्गः ज्ञानं च केवलमनन्त भवन्ति तुष्टा त्वत्तो नृणां किमु सपत्नजयादिराशीः। श्रीशुक उवाच अदित्यैवं स्तुतो राजन् भगवान् पुष्करे क्षणः क्षेत्रज्ञः सर्वभूतानामिति होवाच भारत। श्रीभगवानुवाच देवमातर्भवत्या मे विज्ञातं चिरकाङ्क्षितं यत्सपत्नैर्हृतश्रीणां च्यावितानां स्वधामतः तान् विनिर्जित्य समरे दुर्मदानसुरर्षभान् प्रतिलब्धजयश्रीभिः पुत्रैरिच्छस्युपासितुम् इन्द्रज्येष्ठैः स्वतनयैर्हतानां युधिविद्विषां स्त्रियो रुदन्तिरासाद्य द्रष्टुमिच्छसि दुःखिताः आत्मजान् सुसमृद्धांस्त्वं प्रत्याहृतयशश्रियः नाकपृष्ठमधिष्ठाय क्रीडतो द्रष्टुमिच्छसि प्रायोऽधुना ते सुरयूथनाथा अपारणीया इति देवि मे मतिः यत्तेऽनुकूलेश्वर विप्रगुप्ता न विक्रमस्तत्र सुखं ददाति अथाप्युपायो मम देवि चिन्त्यः सन्तोषितस्य व्रतचर्यया ते ममार्चनं नार्हति गन्तुमन्यथा श्रद्धानुरूपं फलहेतुकत्वात् त्वयार्चितश्चाहमपत्यगुप्तये पयोव्रतेनानुगुणं समीडितः स्वांशेन पुत्रत्वमुपेत्य ते सुतान् गोप्तास्मि मारीच तपस्यधिष्ठितः उपधावपतिं भद्रे प्रजापतिमकल्मषं मां च भावयति पत्यावेवं रूपमवस्थितं नैतत्परस्मा आख्येयं पृष्टयापि कथञ्चन सर्वं सम्पद्यते देवी देवगुह्यं सुसंवृतम्। श्रीशुक उवाच एतावदुक्त्वा भगवांस्तत्रैवान्तरधीयत अदितिर्दुर्लभं लब्ध्वा हरिर्जन्मात्मनि प्रभोः उपाधावत्पतिं भक्त्या परया कृतकृत्यवत् स वै समाधियोगेन कश्यपस्तदबुध्यत प्रविष्टमात्मनि हरेरंशं ह्यवितथेक्षणः सोदित्यां वीर्यमाधत्त तपसा चिरसंभृतं समाहितमना राजन् दारुण्यग्निं यथानिलः अदितेर्धिष्ठितं गर्भं भगवन्तं सनातनं हिरण्यगर्भो विज्ञाय समीडे गुह्यनामभिः ब्रह्मोवाच जयोरुगाय भगवन्नुरुक्रम नमोऽस्तु ते नमो ब्रह्मण्यदेवाय त्रिगुणाय नमो नमः नमस्ते पृश्निगर्भाय वेदगर्भाय वेधसे त्रिनाभाय त्रिपृष्ठाय शिपिविष्टाय विष्णवे त्वमादिरन्तो भुवनस्य मध्यमनन्तशक्तिं पुरुषं यमाहुः कालो भवानाक्षिपतीश विश्वं स्रोतो यथान्तः पतितं गभीरम् त्वं वै प्रजानां स्थिरजङ्गमानां प्रजापतीनामसि सम्भविष्णुः
दिवौकसां देवदिवश्च्युतानां परायणं नौरिव मज्जतोऽप्सु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे वामनप्रादुर्भावे 17.